गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे ரம்யஜாமாதரம் முனிம். நீர் கேமரா செட் பண்ணிக்கோ, கரெக்டாக பூர்த்தி தெரிஞ்சுடல. யோ நித்யமச்சுதபதாம்புஜயுக்மருக்மவ்யாமோஹதஸ்தரிதராணி திருணாய மேனே ஸ்மத்குரோः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये. श्रीमते रामानुजाय नमः. परम अशेषचिरचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्तकल्याणनिधये विष्णवे नमः. परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरति तत्परोपाध्यालीढं विवशवशुभस्यास्पदमिति श्रुतिन्यायापेतं जगति विततं मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः. श्रीमद् वेदार्थ संग्रहे पंचत्रिंशः वर्गः. ईश्वरे निर्विकारत्वं कथमपि शरीरशरीरिभावाधीन अभेद अंगीकारेण परिरक्षितं भवति इति समर्थनम्. तदत्र आक्षेपपुरस्सरं समाधानं विधत्ते. जगतः ब्रह्मात्मकत्वं शरीरात्मभावेनैव इति समर्थितम्. तदेवं कार्यकारणभावादिमुखेन कृत्स्नस्य चिरचिद्वस्तुनः परब्रह्म प्रकारतया तदात्मकत्वं संपूर्णं शरीरं जगत् परमपुरुषस्य शरीरम्, अतः इदं जगत् तदात्मकं परब्रह्मात्मकं. कारणावस्थायां कार्यावस्थायामपि तदात्मकं. कार्यं भवद्वर्तते तन्मध्यावस्थायामपि तदात्मकमेव. कारणावस्थातः यावता कार्यावस्था प्राप्तिः न भवति तावत्पर्यन्तं कारणावस्थायामेव वर्तते. विभिन्नरीत्या इति कृत्वा तदानीमपि सार्वकालिकरूपेण इदं जगत् तदात्मकं परब्रह्मात्मकं. कार्पासावस्थायामपि परब्रह्मात्मकं, तन्त्वावस्थायामपि परब्रह्मात्मकं. वस्त्रं भवद्वर्तते न निर्मितमिदानीं पर्यन्तं पूर्णरूपेण निर्मीयमाणं वर्तते कुविन्दस्य गृहे, तदानीमपि तदात्मकं. यदा च विनिर्माय वस्त्रं सिद्धमभूत् तदानीमपि तद्वस्त्रं परब्रह्मात्मकम्. अतः सूक्ष्म अवस्थायामपि तत् परं ब्रह्म,
सूक्ष्म चिदचित् शरीरम स्थूलावस्थायामपि इदं परं ब्रह्म स्थूल चिदचित् शरीरम तदेव शरीरात्मभावः इत्याकारकस्य तस्य प्रमेयविशेषस्य आधारेण परमपुरुषस्य इदम् अघटितघटनासामर्थ्यं वयम् अवगन्तुं शक्नुमः, अधिगन्तुं शक्नुमः। तदीयं वैभवं स्पष्टरूपेण विज्ञाय तदुपासनं कर्तुं शक्नुमः इत्यभिप्रायः। परमपुरुषस्य उपासनमिति चेत् विश्वस्वरूपेण प्रपञ्चरूपेण विद्यमानस्य तस्य विश्वरूपस्य विश्वस्वरूपस्य परमपुरुषस्य साक्षात्कारः। नाम सर्वेष्वपि पदार्थेषु सम्पूर्णेऽस्मिन् प्रपञ्चे तदात्मकत्वानुसन्धानम् इत्यर्थः। तत्तु शरीरशरीरीभावमुखेनैव भवति। अतः स्पष्टयन्ति शरीरात्मभावेनैव तदात्मकत्वम् इति। शरीरात्मभावेनैव तदात्मकत्वं परमपुरुषात्मकत्वं सम्पूर्णस्य प्रपञ्चस्य इत्युक्त्या प्रपञ्चगतदोषाणाञ्च सम्भवः परमपुरुषे न भवितुमर्हति। विकारः परमपुरुषे न, निर्विकारत्वमपि परिरक्षितं भवति। तत् कथमिति अग्रे प्रतिपादयिष्यति। तदर्थं वक्ति ननु इति आक्षिप्य तस्य समाधानं दर्शयति। ननु च परस्य ब्रह्मणः स्वरूपेण परिणामास्पदत्वं निर्विकारत्वनिरवध्यत्व श्रुतिव्याकोपप्रसंगेन निवारितं प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोधात् इत्येकविज्ञानेन सर्वविज्ञानप्रतिज्ञानं मृत्कार्यदृष्टान्ताभ्यां परमपुरुषस्य जगदुपादानकारणत्वं च प्रतिपादितम्। उपादानकारणत्वं च परिणामास्पदत्वमेव कथमिदमुपपद्यते? अत्रोच्यते सजीवस्य प्रपञ्चस्य अविशेषेण कारणत्वमुक्तं। तत्र ईश्वरस्य जीवरूपपरिणाम अभ्युपगमेः तत्र ईश्वरस्य जीवरूपपरिणाम अभ्युपगमे नात्मा श्रुतेर्नित्यत्वाच्च ताभ्यः इति विरुध्यते। वैषम्यनैर्घृण्यपरिहारश्च जीवानाम् अनादित्वाभ्युपगमेन तत्तत्कर्मनिमित्ततया प्रतिपादितः। वैषम्यनैर्घृण्ये न सापेक्षत्वात् न कर्माविभागादिति चेन्न अनादित्वाद् उपपद्यते चाप्युपलभ्यते च इति अकृताभ्यागमकृतविप्रणाशप्रसङ्गश्च अनित्यत्वे भिहितः।
तथा प्रकृतेरपि अनादिताः श्रुतिभिः प्रतिपादिता अजामेकां लोहितशुक्लकृष्णां बह्वीं प्रजां जनयन्तीं सरूपाम् अजोह्येको जुषमाणोऽनुशेते जहात्येनां भुक्तभोगामजोऽन्यः इति प्रकृतिपुरुषयोरजत्वं दर्शितम् अस्मान्मायी सृजते गृह्णते च अस्मान्मायी सृजते विश्वमेतत्तस्मिंश्चान्यो मायया सन्निरुद्धः मायां तु प्रकृतिं विद्यान्मायिनं तु महेश्वरम् इति प्रकृतिरेव स्वरूपेण विकारास्पदमिति च दर्शयति गौरनाद्यन्तवती सा जनित्री भूतभाविनी इति च स्मृतिश्च भवति प्रकृतिं पुरुषश्चैव विध्यनादि उभावपि भूमिरापो नलो वायुः खन्मनो बुद्धिरेव च अहंकार इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ये दन्धारीयते जगत् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् इत्यादिका एवञ्च प्रकृतेरपि ईश्वरशरीरत्वात् प्रकृतिशब्दोऽपि तदात्मभूतस्य ईश्वरस्य तत्प्रकारसंस्थितस्य वाचकः पुरुषशब्दोऽपि तदात्मभूतस्य ईश्वरस्य पुरुषप्रकारसंस्थितस्य वाचकः अतः तद्विकाराणामपि तथैवेश्वरः आत्मा तदाह व्यक्तं विष्णुस्तथा व्यक्तं पुरुषः काल एव च स एव क्षोभको ब्रह्मन् क्षोभ्यश्च परमेश्वरः इति अतः प्रकृतिप्रकारसंस्थिते परमात्मनि प्रकारभूतप्रकृत्यंशे विकारः प्रकार्यंशे च अविकारः एवमेव जीवप्रकारसंस्थिते परमात्मनि च प्रकारभूतजीवांशे सर्वे च पुरुषार्थाः प्रकार्यंशे प्रकार्यंशो नियन्ता निरवध्यः सर्वकल्याणगुणाकरः सत्यसङ्कल्प एव तथा च सति कारणत्वस्थ ईश्वरः कारणत्वस्थे ईश्वरे एव इति कारणावस्थः ईश्वर एवेति तदुपादानकजगत्कार्यावस्थोऽपि स एवेति कार्यकारणयोरनन्यत्वं सर्वश्रुत्यविरोधश्च भवति शरीरी भावाधारेण अथवा शरीरात्मभावाधारेण सर्वश्रुत्यविरोधः एकः चमत्कारः इति वक्तुं शक्यते। मैजिक शरीरात्मभावमुपादाय सर्कस् क्रियते चेत् तदानीं सर्वश्रुत्यविरोधः साधितो भवति। अतः प्रथमम् आक्षेपं दर्शयित्वा विस्तरशः समाधानम् इदमित्थन्त्वेन रूपेण श्रुतिवाक्यं स्मृतिवाक्यं च उपादाय समन्वयपुरस्सरं प्रतिपादयन्ति। परमपुरुषः स्वयमेव बहु भवति,
उक्तञ्च बहुस्यां प्रजायेयेति। तदानीं परमपुरुषः उपादानकारणं तदुच्यते अङ्गीक्रियते च अस्माभिरपि। परं ब्रह्मैव उपादानकारणम्। यथा मृदः घटं प्रति उपादानकारणत्वं तथा प्रपञ्चं प्रति परमपुरुषस्य उपादानकारणत्वम्। अत एव स्वोपादानकं ब्रह्म इत्युच्यते। स्वयमेव उपादानकारणरूपेण अवतिष्ठते इदं परं ब्रह्म। जगत् प्रति प्रपञ्चं प्रति, यतोहि स्वयमेव प्रपञ्चः अहमेव बहुभवेयम्। यदि उपादानकारणत्वं तर्हि परिणामः। यद् उपादानं तत् परिणामास्पदं। लोके दृष्टं कार्पासः उपादानकारणम्, अतः तत् तन्तुपटादिरूपेण परिणामस्य कृते आस्पदं भवति, आश्रयस्थानं भवति। मृद्विकाररूपघटशरावादिकं मृदि भवति, अतः मृत् उपादानकारणम्। उपादानकारणे मृदि घटशरावादि परिणामास्पदत्वं विकाराश्रयत्वं वर्तते। ब्रह्मैव स्वयं स्वरूपरूपेण परिणामं प्राप्नोति इति चेत् ब्रह्मस्वरूपे परिणामास्पदत्वम् अनिवार्यं खलु। परं ब्रह्म निर्विकारं कथं भवेत्? परं ब्रह्म परिणामास्पदं। यथा अस्मत्कृते अस्मच्छरीरस्य कृते बाल्ययौवनाद्यवस्था विशेषादिकं भवति, यथा अहं जीवः मयि ज्ञानसङ्कोचविकासादिरूपेण परिणामो भवति, तथा परमपुरुषे स्वयमेव परं ब्रह्म प्रपञ्चरूपेण भवति। अतः परिणामास्पदत्वं तस्मिन् परे ब्रह्मणि। तदानीं निर्विकारश्रुतीनां विरोधः। इदं परं ब्रह्म निर्विकारं शुद्धं विकारास्पदमेव न भवति इत्यादि श्रुतयः प्रकुप्येयुः। निरवध्यं निर्विकारम् इत्यादि श्रुतीनां कोपः, व्याकोपः, विशेषेण कोपः। नाम ताः श्रुतयः विरुद्धाः भवन्ति इत्यर्थः। नाम तासां श्रुतीनां परमपुरुषे अन्वयो न भवति, यतोहि विकारोऽस्ति। निर्विकारं परं ब्रह्म, निरवध्यं परं ब्रह्म इति वक्तुं न शक्यते। सावध्यं सविकारं परं ब्रह्म इत्येव वक्तव्यं, यतोहि स्वयमेव बहु भवति, स्वयमेव उपादानकारणं भवति। उपादानम् इति चेत् परिणामास्पदमेव। तत्र दृष्टान्तः अपि दर्शितः। यथा मृत् घटशरावादिरूपेण परिणामं प्राप्नोति तथा इत्येवं रूपेण दृष्टान्तः। प्रतिज्ञा एवं दृष्टान्तः। स्वयमेव बहु भवति। एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा उक्ता। यथा मृण्मयम् एकं
मृत् विज्ञानेन मृण्मयानां मृद्विकाराणां घटचरावादीनां ज्ञानं भवति तथा इत्यपि दृष्टान्तः उच्यते। एवम् इयं प्रकृतिः प्रपञ्चः एकविज्ञानेन सर्वविज्ञानप्रतिज्ञानं मृत्कार्यदृष्टान्तः इति ताभ्यां परमपुरुषस्य उपादानकारणत्वम्। मृद्घटदृष्टान्तः दर्शितः एवञ्च एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा उक्ता। एकस्य ज्ञानेन सर्वस्य ज्ञानं भवति। यथा सौम्य एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् तथा एकस्य अस्य सतः ज्ञानेन सच्छब्दवाच्यस्य परमपुरुषस्य ज्ञानेन प्रपञ्चस्य ज्ञानम्। अतः सच्छब्दवाच्यं परं ब्रह्म उपादानकारणं यथा मृत्यु उपादानकारणं तथा दृष्टान्तः मृदि विकाराः भवन्ति घटचरावादिरूपेण एवं प्रपञ्चरूपेण विकारः परमपुरुषे भवति। तदानीमेव प्रतिज्ञा एवञ्च दृष्टान्तः एतदुभयमपि समन्वितं भवति। उपादानकारणत्वञ्च परिणामास्पदत्वमेव। अतः निर्विकारत्वश्रुतिः निरवध्यत्वश्रुतिः तस्य व्याकोपो भवति खलु तत् कथमपि निवारितुं न शक्यते। निवारणीयं चेत् परिणामास्पदत्वं नास्ति इति वक्तव्यम्। तत् कथमुच्यते भवद्भिः? एवं शरीरात्मभावेन अङ्गीक्रियते चेदपि शरीरगताः दोषाः शरीरिणि भवेयुः खलु। इति आक्षेपे प्राप्ते कथमिदमुपपद्यते इति जिज्ञासायां सत्याम् अत्रोच्यते। तदिदं समाधानमभिधीयते। सजीवस्य प्रपञ्चस्य अविशेषेण कारणत्वमुक्तम्। कारणं ब्रह्मा इति चेत् तदानीं केवलं परं ब्रह्मतत्त्वस्य एकस्यैव कारणत्वं नास्ति भोः। जीवेन सहितस्यैव परमपुरुषस्य कारणत्वं, प्रकृत्या सहितस्यैव परमपुरुषस्य कारणत्वं। यतोहि कारणं परं ब्रह्म प्रकृतिं जीवञ्च विहाय न भवति। यतोहि अनयोः द्वयोः शरीरात्मभावः सम्बन्धः। शरीरात्मभावः तयोरेव भवति ययोः अविनाभावेन स्थितिः। यावदवसानम् अविनाभावेन स्थितिः, अवसानमेव नास्ति। अतः जीवस्यापि नित्यत्वं प्रकृतेरपि नित्यत्वं। नित्या प्रकृतिः नित्यः जीवः नित्यरूपे ईश्वरे नित्यरूपेण अविनाभावेन भवति। कारणं ब्रह्म इति चेत् एकमेव तत् परं ब्रह्म स्वरूपरूपं ब्रह्म। विनैव जीवः कारणं न, विनैव प्रकृतिः कारणं न। यतोहि विना तद् भवितुमेव नार्हति। जगतीतले निर्विशेषं वस्तु एव नास्ति। निर्विशेषस्य वस्तुनः एव अभावात् निर्विशेषस्य वस्तुनः एव अभावात् सर्वमभूत्।
20-25 मिनट। निर्विशेषस्य वस्तुनः एव अभावात् निर्विशेषं परब्रह्म कारणम् इति नाङ्गीक्रियते। निर्विशेषं परब्रह्म कारणमिति श्रुतिः अपि न वक्ति। यतोहि निर्विशेषं परब्रह्म भवितुमेव नार्हति। सविशेषमेव परब्रह्म जीवेन सहितमेव परब्रह्म कारणं भवति। प्रकृत्या सहितमेव परब्रह्म कारणं भवति। अतः सजीवस्य प्रपञ्चस्य अविशेषेण कारणत्वं निर्विशेषेण कारणत्वं नास्ति, सविशेषेण कारणत्वं। जीवसहितस्यैव प्रपञ्चस्य कारणत्वं। जीवसहितस्यैव प्रपञ्चस्य इत्येतत् जीवसहित प्रकृतिसहित नाम चेतनाचेतनसहितं परं ब्रह्म कारणम्। कारणं ब्रह्म तेन कार्यम्। तत् ईश्वरस्य जीवपरिणामाभ्युपगमे। ईश्वरः जीवपरिणामः इत्यपि नाङ्गीक्रियते। तदानीं नात्मा श्रुतेः नित्यत्वाच्यताभ्यः इति विरुध्यते। न आत्मा जीवः परमपुरुषस्य परस्तादभवत्। तयोः द्वयोः अपि नित्यत्वं। कयोः? जीवपरयोः द्वयोः अपि। जीवः परमपुरुषात् समुद्भूतः न। जीवः परमपुरुषस्य शरीररूपेण सर्वदा विद्यमानः। सर्वदा विद्यमानः, कारणावस्थायां कार्यावस्थायाम्। जीवः तस्य शरीरम्, अतः शेषः। अतः सजीवस्यैव तस्य प्रपञ्चस्य कारणत्वम्। कारणावस्थायामपि प्रपञ्चः एव सः सूक्ष्मावस्थायामस्ति। अतः प्रपञ्चात् प्रपञ्चो भवति, कारणप्रपञ्चात् कार्यप्रपञ्चो भवति। कारणप्रपञ्चात् चेतनाचेतने सहितात् ईश्वरात् चेतनाचेतनसहितः ईश्वरः भविष्यति भवति। सूक्ष्म चिदचित् विशिष्ट परमपुरुषात् स्थूल चिदचित् विशिष्टः परमपुरुषः जायते। प्रपञ्चो भवति, विस्तारं प्राप्नोति। तत्र ईश्वरस्य जीवरूपपरिणामाभ्युपगमे। ईश्वरस्य जीवरूपपरिणामाभ्युपगमे नात्मा श्रुतेः नित्यत्वाच्यताभ्यः। आत्मा न जायते। कुतः? श्रुतेः। श्रुतिरेव आत्मानं नित्यरूपेण उपपादयति। नित्यत्वात्। अस्तु, जीवोऽपि नित्यः। तर्हि जीवेषु विषमता किमर्थम्? एकः जीवः पापी, अपरः जीवः पुण्यशाली। चेत् तदानीं सापेक्षत्वात् इत्युक्तं। सापेक्षत्वात् चेत् कर्मसापेक्षत्वात् इत्यर्थः। कर्मापेक्षया विषमता।
वैषम्य नैर्घृण्यं कर्मापेक्षया भवति। कर्म निमित्ततया प्रतिपादितः वैषम्य नैर्घृण्ये न सापेक्षत्वात्। न कर्मा विभागादिति चेन्न अनादित्वादुपपद्यते च उपलभ्यते च। तेन अकृतम् अभ्यागतमित्यपि न कृतं गतमित्यपि न। अकृतं नागच्छति, कृतमेव यशः अनुभुक्ते। कृतं प्रणाशं न प्राप्नोति। अतः तत्र स्पष्टयति अकृत अभ्यागम कृत विप्रणाश प्रसंगश्च अनित्यत्वे अभिहितः। यदि आत्मा नित्य अनित्यः भवति तदानीं तेन कृतम् अपगच्छति। अस्मिन् जन्मनि यत् कृतं तत् अपगच्छति। आगामि जन्मनि सः नूतनः एव। अतः तदीयं जन्म पूर्वानुगुणम् इति नियमो न भवति। अकृतस्य प्राप्तिः कृतस्य नाशः। पूर्वस्मिन् जन्मनि पुण्यकार्यादिकं कृतं तर्हि अस्मिन् जन्मनि तस्य अनुवृत्तिरपि न भवति। तर्हि तदनुगुणजन्मप्राप्तिः इत्यपि न स्यात्। अतः जीवस्य नित्यत्वम् अङ्गीकर्तव्यमेव। अतः एव श्रुतिः जीवस्य नित्यत्वमेव उपपादयति। जीवः कदापि परमपुरुषात् समुत्पन्नः न भवति। उत्पादितः चेत् सः केवलं शरीरात् शरीरान्तरे तदीयकर्मानुगुणं संयोजयति। पूर्वस्मिन् जन्मनि यत् कृतं यत् कर्म तस्मिन् वर्तते अनाद्यविद्यासञ्चितपुण्यपापादिरूपं तदनुगुणत्वेन रूपेण जन्म जन्मान्तरं प्राप्नोति। नाम जन्म जन्मान्तरेषु भिन्न भिन्न शरीरादि सम्बन्धं प्राप्नोति इत्यर्थः। अतः स्पष्टयति अनित्यत्वे अभिहितः। अनित्यत्वं यदि अभिहितं प्रोक्तं तदानीम् अकृत अभ्यागमः कृत विप्रणाशप्रसङ्गः अपि भवति। अतः जीवस्य अनित्यत्वं न प्रोक्तं। जीवस्य नित्यत्वं प्रोक्तं। तथा प्रकृतेः अपि प्रपञ्चस्यापि प्रकृतेः अपि अचेतनस्यापि श्रुतिभिः नित्यत्वं प्रतिपादिता। श्रुतिरेव वक्ति अजामेकाम् अजां न जायते इति अजा। का एषा प्रकृतिः एका लोहितशुक्लकृष्णा सत्त्वरजस्तमोमयी। बह्वीं प्रजां जनयन्तीं स्वरूपां। सा प्रकृतिः बह्वीं प्रजां जनयति। बह्वीनां प्रकृतीनां जनयित्री भवति। प्रकृत्या सह जीवस्यापि अजत्वं वक्ति। अजो ह्येको जुषमाणोऽनुशेते जहात्येनां भुक्तभोगामजोऽन्यः। एकः अजः जुषमाणः भुज्यमानः भोगं कुर्वाणः अनुशेते। भुक्तभोगाम् अन्यः अजः जहाति।
इति प्रकृतिपुरुषयोः द्वयोः अपि अजत्वं दर्शितम्। या एषा प्रकृतिः वर्तते ताम् उपादाय एव एषः परमपुरुषः सृष्टिं करोति। अस्मात् मायी सृजते विश्वम्। माया अस्मिन् अस्ति इति मायी, माया नाम प्रकृतिः, माया अस्मिन् अस्ति परमपुरुषे वर्तते। अतः अस्मात् मायायाः परस्तादेव मायी जगत् सृजति। अतः मायां तु प्रकृतिं विद्यात् मायिनं तु महेश्वरम् इत्युक्तम्। तस्मिंश्च अन्यो मायया, तस्मिन् मायाम् उपादाय एमां सृष्टिं करोति। तस्मिन् सृष्टे विश्वे अपरः एकः अन्यः कः जीवः मायया प्रकृत्या एव सम्यक् निरुद्धः, निःशेषेण रुद्धः, बन्धितः। नाम अन्यः इति जीवः। वयं जीवाः अस्मिन् प्रपञ्चे सम्यक् निःशेषेण रुद्धाः, बन्धिताः। यावत् प्रयत्नपूर्वकं बहिरागन्तुं प्रयत्नं कुर्मः, बहिरागच्छामः, तावत् अधिकादधिकम् अस्मिन् प्रपञ्चे एषः निःशेषेण रुद्धो भवति। कैसे भी बाहर नहीं आ पाएगा, कथमपि बहिरागन्तुं न शक्नोति इत्याकारिका स्थितिराया आगच्छति। एवं निःशेषेण रुद्धः, अतः निरुद्धः इति वदति, निःशेषेण सम्पूर्णरूपेण इत्यर्थः। बाल्ययौवनाद्यवस्थास्वपि बन्धितः। ब्रह्मचर्य गृहस्थ वानप्रस्थ संन्यासाश्रमेष्वपि बन्धितः। आश्रमात् आश्रमान्तरं गत्वा इतोपि अतिशयेन वयं बन्धिताः भवामः। ब्रह्मचर्यात् आश्रमात् आगत्य गृहस्थाश्रमे तु बन्धितः एव भवति संसारमुपादाय। तस्मात् वानप्रस्थो भवति इति वचनं, परन्तु तदानीमपि बन्धितः एव। संन्यासो भवति तदानीं तु सम्पूर्ण प्रजा समुदायस्यैव एषः मार्गदर्शी महर्षिः भवति। एवं तु अनेक संसारी प्रजानां कृतेपि एषः निर्णायकस्थाने भूत्वा बहूनां संसाराणां कृते एष एव बन्धकस्थानरूपेण भवति। एवमेव वयं सद्यः अपि प्रपञ्चे पश्यामः। अतः मायया सम्यक् निरुद्धः अयम्। तदेव अस्मद्गुरवः वारं वारं कथयन्तः आसन्। அவன் என்னெல்லாம் பண்ணாலும் எங்கே போனாலும் தப்பிச்சுக்கொண்டு போகவே முடியாது. எங்கே இப்படி போனால் அங்கே மாட்டிக்கணும், அங்கே போனால் இங்கே இப்படி மாட்டிக்கணும், எங்கெல்லாம் மாட்டிட்டு தான் ஆகணும். மாட்டல்ங்கிறது பந்தனம். अतः यदस्माकम् अस्मत्कृते वर्णानुगुणम् आश्रमानुगुणं च
विहितं कर्तव्यादिकं वर्तते, दायित्वानुगुणं, स्थानानुगुणं, ग्राम परिसराद्यनुगुणं च अस्माकीनं यत् दायित्वं भवति तत् कथमपि अस्माभिः निर्वहणीयमेव। कर्तव्याच्युतो भवितुं नार्हति। कृतः एव कुर्वन्नेव कृतकृत्यः भवितुमर्हति। अतः प्रकृतिरपि अनादि, जीवोऽपि अनादि। अनाद्या प्रकृत्या अनादिना जीवेन सहितः अयम् ईश्वरः एव प्रपञ्चरूपेण भवति। स्पष्टयति। प्रकृतिरेव स्वरूपेण विकारास्पदमिति च दर्शयति। प्रकृतिरेव विकारास्पदं, शरीरमेव विकारास्पदं। गौरनाद्यन्तमती सा जनित्री भूतभावना। गौरनाद्यन्तवती, भूमि अनादि अंतवती, सा का प्रकृति जनित्री, सा एव भूतभाविनी। पंचभूतरूपेण सा एव भवति। सा प्रकृति एव पृथिव्यप्तेजो वायुवात्मना भवति। प्रकृतिं पुरुषं चैव विध्यनादि उभावपि। प्रकृतिः पुरुषः उभौ अपि अनादि। अनादि इति विद्धि इति विधानं करोति। एवमेव जानीहि इति स्पष्टरूपेण उपपादयति। इति चेत् प्रकृतिरपि अनन्ता, जीवोऽपि अनन्तः। अनादि अंतवत्, अनाद्यन्तवती, न आदिः न अन्तः अनयोः द्वयोः अपि। विध्यनादि भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इति यम्मे भिन्ना प्रकृतिरष्टधा। अहमेव इमां प्रकृतिम् अष्टधा कृत्वा बहु भवामि। प्रकृतिरेव भूतभाविनी। कथं भूतभाविनी चेत् तदपि दर्शयति। प्रकृतेर्महान् महतो अहंकारः, अहंकारात् पञ्चतन्मात्राणि पञ्चभूतानि उच्यते खलु। तत्सर्वमपि तस्मादेव। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् इमाम् अन्यां येषां प्रकृतिं परां प्रकृतिं मे विद्धि। मम एव एषा प्रकृतिः। मम एव चेत् मम शरीरमेव। यथा मम शरीरमेव इदं तथा तस्य परमपुरुषस्य शरीरमेव सा प्रकृतिः। सा प्रकृतिरेव एवं रूपेण भूमिः आपः अनलः वायुः इत्यादि रूपेण भवति। अतः एषा प्रकृतिः परमपुरुषः एव। अतएव इंद्र वायु अग्नि कुबेर प्रभृतयः इमे सर्वेपि परमपुरुषस्य स्वरूपाः एव। तदीय शरीरमेव खलु। भिन्ना प्रकृतिरष्टधा। जीवभूतां अपरेय जीवभूतां महाबाहो येदं धार्यते जगत्।
जीवभूताम् इमां प्रकृतिं मे परां विद्धि, परां प्रकृतिं विद्धि, मे विद्धि, यया प्रकृत्या इदं जगत् धार्यते। संपूर्णं जगत् पृथिव्यापस्तेजो वायुवादिकं निखिलमपि धार्यते। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। स्वां प्रकृतिम् अहम् अवष्टभ्य वारं वारं विसृजामि। किमिति विसृजामि? प्रपञ्चमिति विसृजामि। भूमिः, आपः, अनलः इत्यादि रूपेण, राष्ट्रम् इत्येवं रूपेण, तरुगुल्मादिरूपेण, पर्वतमहीधरादिरूपेण अहं यत् सृष्टिं करोमि, विसृजामि इति चेत् मयाध्यक्षेण अहमेव अध्यक्षो भूत्वा एतस्य सृष्टिं करोमि। चराचरं निखिलमपि जगत् सृज्यते मयाध्यक्षेण सूयते। एवं प्रकृतेरपि ईश्वरशरीरत्वात् प्रकृतिशब्दोऽपि तदात्मभूतस्य ईश्वरस्यैव वाचकः। प्रकृतिः इति चेत् परमपुरुषात्मा प्रकृतिः, नाम प्रकृतिशरीरः परमपुरुषः। एवञ्च भूमिः इति चेत् भूमिशरीरः परमात्मा, भूमिः तस्य शरीरं, वायुः तस्य शरीरं। अतः वायुः इति चेदपि वायुशरीरः परमात्मा उच्यते। तदात्मभूत परमात्मात्मकः एव वायुशब्देन उच्यते। परमात्मा एव तस्यापि आत्मा। तदात्मकः वायुः, तदात्मका आत्मिका भूमिः, तदात्मकम् आकाशम्, तदात्मकः अहं, तदात्मकः त्वं, तदात्मकः सः। सर्वोऽपि तदात्मकः एव। अतः सर्वेऽपि शब्दाः तस्यैव वाचकः। यतोहि आत्मा सः स एव मुख्यः। मय्यपि स एव आत्मा, अतः स एव मुख्यः, अहं न मुख्यः। यतोहि अहं शरीरं, मदीयम् इदं पाञ्चभौतिकं शरीरमपि तस्य शरीरम्, अहं जीवः अपि तस्य शरीरम्। अतः स एव मय्यपि मुख्यवृत्तः। अतः मद्वाचकः शब्दः अपि तस्यैव वाचकः, त्वद्वाचकः शब्दोऽपि तस्यैव वाचकः। अहं त्वम् इत्यादिना अपि तच्छरीरः परमात्मा एव उच्यते। नाम तदात्मा परमात्मा एव उच्यते, तदात्मकः जीवः एव उच्यते। तदात्मभूतस्य ईश्वरस्य पुरुषप्रकारसंस्थितस्य वाचकः। अतः तद्विकाराणामपि तथैव ईश्वरः आत्मा। तद्विकाराणां, प्रकृतिविकाराणां, भूमिरापो अनलो वायुः इत्यादीनामपि स एव आत्मा, ईश्वरः एव आत्मा। व्यक्तं विष्णुस्तथा व्यक्तं पुरुषः काल एव च। विष्णुः एव व्यक्तः, विष्णुः एव अव्यक्तः, पुरुषः अपि स एव, कालः अपि स एव विष्णुः, स एव क्षोभः, क्षोभकः, स एव क्षोभ्यः। क्षोभं नाशं करोति सः, नाशमाप्नोति सः, तदीयं शरीरं नाशं प्राप्नोति, क्षीणं भवति, शरीरं सूक्ष्मतां प्राप्नोति। ज्ञानसङ्कोचादिना विस्तृतं प्राप्तः अयं जीवः ज्ञानसङ्कोचादिना ज्ञानसङ्कोचं प्राप्य सङ्कुचितो भवति।
कथं संकुचितो भवति इति चेत् तावान् सूक्ष्मो भवति नाम रूप विभाग अनर्ह दशापन्नो भवति। एवं रूपेण अस्मत्कृते स्पष्ट प्रतिपत्तिः भवेत्, ततः उपपादयन्ति। सूक्ष्मता इति चेत् कीदृशी सूक्ष्मता? व्यक्तता एव न भवति, अव्यक्तरूपत्वं भवति। अव्यक्तमिति चेत् व्यक्ति भवति इति चेत् कोऽर्थः? नाम्ना रूपेण गृह्यते इत्यर्थः। अव्यक्तो भवति इति चेत् कोऽर्थः? नाम्ना रूपेणापि न दृश्यते इत्यर्थः। लोकेपि किंचित कार्यम भवति चेत् कुछ काम में मैं तो अव्यक्त रूप में रहता हूँ ऐसा बोलते। नाम नामना रूपेण च मदीय स्थानं तत्र मा भवतु, परन्तु अहं पृष्ठभागे भवामि। अव्यक्त रूपेण सूक्ष्म रूपेण भवति। व्यक्त रूपेण तदीयाः विद्यार्थिनः शिष्याः पुत्राः पौत्राः एवं रूपेण भवति। निर्वाहकः एवमेव करोति। सः पृष्ठभूमौ भवति, अन्यान् सम्प्रेष्य तदीयं कार्यं साधयति। अतः अव्यक्तरूपेण भूत्वा कार्यं साधयति। परमपुरुषः एवम् अव्यक्तरूपेणापि भवति, व्यक्तरूपेणापि भवति। व्यक्तः अपि विष्णुः, अव्यक्तः अपि विष्णुः, क्षोभ्यः अपि विष्णुः, क्षोभकः अपि विष्णुः। अतः वदन्ति स एव क्षोभको ब्रह्मन् क्षोभ्यश्च परमेश्वरः। स एव इति चेत् परमेश्वरः एव, विष्णुः एव। अतः प्रकृतिप्रकारसंस्थिते परमात्मनि प्रकृतिप्रकारः परमात्मा, जीवप्रकारः परमात्मा। प्रकारभूतः कः? प्रकृतिः एव। प्रकारभूत प्रकृत्यंशे एव विकारः, प्रकारीभूत परमात्मांशे विकारो नास्ति। सः निरवध्यः, निर्विकारः, शुद्धः, समस्तकल्याणगुणाकरः, हेयप्रतिभटः। अतः प्रकार्यंशे च अविकारः। एवमेव जीवप्रकारसंस्थिते परमात्मनि अपि प्रकारभूतजीवांशे एव सर्वे अपुरुषार्थाः। अज्ञानं सर्वमपि एतस्मिन्नेव। परमपुरुषे पूर्णरूपेण पुरुषः समस्तकल्याणगुणाकरः। हेयगुणाः सर्वेपि जीवे एव। प्रकार्यंशे प्रकार्यंशः जीव परमात्मांशः, सः नियन्ता, निरवध्यः, सर्वकल्याणगुणाकरः, सत्यसङ्कल्पः एव। तदार्थ सति कारणत्वस्थः ईश्वरः, कारणावस्थः ईश्वर एव, कार्यावस्थः अपि ईश्वरः एव। तदुपादानकत्वं जगत्कार्यावस्थोऽपि। कारणावस्थायामपि तस्य उपादानत्वं, कारणावस्थायामपि तस्य उपादानत्वम्। अतः तदुपादानकत्वं परमात्मोपादानकत्वं जगत्कार्यावस्थोऽपि स एव इति कार्यकारणयोः अनन्यत्वं। कार्यं तत् कारणञ्च एतत् कार्यकारणयोः एकत्वं। कारणं कारणं सूक्ष्मचिदचिद्विशिष्टं ब्रह्म, कार्यं स्थूलचिदचिद्विशिष्टं ब्रह्म। अनयोः द्वयोः ऐक्यं तदेव त्वं तत्त्वमसि। कारणावस्थं यते परं ब्रह्म तत्शब्देन उच्यते। कार्यावस्थं त्वच्छरीरं परं ब्रह्म। असि इति अभेदः, आत्मकत्वमुच्यते। कार्यकारणयोः अनन्यत्वं सर्वश्रुतिविरोधश्च।
तदानीं सर्वश्रुति अविरोधश्च स एवेति कार्यकारणयोः अनन्यत्वं सर्वश्रुत्यविरोधश्च भवति। श्रुतिविरोधः अपि कथमपि परिहृतः भवति। अन्यथा श्रुतिविरोधोऽपि तदवस्थ एव स्यात्। शरीरात्मभाव अङ्गीकारेण तदाधारेण ब्रह्मात्मकत्वप्रतिपादनेन अयं क्लेशः अपि परिहृतो भवति। सर्वश्रुत्यविरोधश्च रक्षितः भवति। श्रुत्युक्तक्रमेण जीवपरमात्मनोः सार्वकालिकशरीरात्मभावः परमपुरुषेण सह निरन्तरसम्बन्धः एतस्यापि परिरक्ष्य तदीयं वैभवमपि प्रतिपादितं भवति अनेन। तदग्रे पुनः ईश्वरगतकारणत्व कार्यत्वयोः मुख्यत्वम्। ईश्वरः एव प्रपञ्चरूपेण भवति, तदानीं कारणत्वमपि मुख्यं कार्यत्वमपि मुख्यम्, एकमपि अमुख्यमिति नास्ति। एकस्मिन् मुख्यत्वम् एकस्मिन् गौणत्वं। कारणं ब्रह्म मुख्यः, कार्यं ब्रह्म गौणः इत्यपि न। प्रपञ्चः गौणः इत्युच्यते खलु, मिथ्यारूपः न भवति, गौणः न भवति। तत् कथम् इति अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः। अशेषचिदचित् The recording has been stopped. दास